अयम अग्नि सुवीर यस्येशे महसौभगस्याः राय ईशे स्वपत्यस्य गोमत ईशे वृत्रः थानाहम् इमं नरो मरुतः सश्चता वृधं यस्मिन्रायस्ये वृधासाः अभिये सन्ति पृतना सुदूढ्यो विश्वाः शत्रुमादभू सत्वं नो रायशिशिहिमीढ्वो अग्ने सुवीर्यस्याः तु विद्युम्न वरिषिष्ठस्य प्रजावतो नमीवस्य शुष्मिणा चक्रिर्यो विश्वा भुवनाभिसासहिश्चक्रिर्देवेष्वादुवा आदेवेषु यतत आसुवीर्य आशंस उत नृणाम् मानो अग्ने मतये मा वीरतायैरीरधाः मा गोतायै सहस पुत्रमानिदेपद्वेषां स्याकृधि शक्धिवार्यस्य सुभग प्रजावतोऽग्ने बृहतोः अध्वरेः सम्राया भूयसा सृजमयो भुना तु विद्युम्न यशस्वताः